Jai Jai Sri Sudarshana. This is Bhagavad Dhyana Sopanam step 3. Shriman Venkatanathārya Kavitarkika Kesari Vedantacharya Varyo me Sannidhattam Sada Hriti. Antarjyotih kimapi yaminam anjanam yoga drishtehe Chintaratnam sulabhamihana siddhi mokshanurupam. Antarjyotih kimapi yaminam anjanam yoga drishtehe Chintaratnam sulabhamihana siddhi mokshanurupam. Antarjyotih kimapi yaminam anjanam yoga drishtehe Chintaratnam sulabhamihana siddhi mokshanurupam. Dīnānātavyasana-shamanam daivatam daivatānām divyam chakshushrutiparishadām drishyate rangamadhye. Dīnānāthavyasana-shamanam daivatam daivatānām divyam chakshushrutiparishadām drishyate rangamadhye. Dīnānāthavyasana-shamanam daivatam daivatānām divyam chakshushrutiparishadām drishyate rangamadhye. Velātīta-shrutiparimalam vedasām maulisevyam प्रादुर्भूतं कनकसरितः सैकते हंसजुष्टे. वेलातीतश्रुतिपरिमलं वेदसा मौलिसेव्यं प्रादुर्भूतं कनकसरितः सैकते हंसजुष्टे. वेलातीतश्रुतिपरिमलं वेदसा मौलिसेव्यं प्रादुर्भूतं कनकसरितः सैकते हंसजुष्टे. लक्ष्मीभूम्योः करसरसिजैर्लालितं रङ्गभर्तुः पादाम्भोजं प्रतिफलति मे भावना दीर्घिकायाम्. लक्ष्मीभूम्योः करसरसिजैर्लालितं रङ्गभर्तुः पादाम्भोजं प्रतिफलति मे भावना दीर्घिकायाम्. लक्ष्मीभूम्योः करसरसिजैर्लालितं रङ्गभर्तुः पादाम्भोजं प्रतिफलति मे भावना दीर्घिकायाम्. चित्राकारां कटकरुचिभिश्चारुवृत्तानुपूर्वां काले दूत्यधृततरगतिं कान्तिलीलाकलाचीम्. चित्राकारां कटकरुचिभिश्चारुवृत्तानुपूर्वां काले दूत्यधृततरगतिं कान्तिलीलाकलाचीम्. जानुच्छायाद्विगुणसुभगां रङ्गभर्तुर्मदात्मा जङ्घां दृष्ट्वा जननपदवी जाङ्घिकत्वं जहाति. जानुच्छायाद्विगुणसुभगां रङ्गभर्तुर्मदात्मा जङ्घां दृष्ट्वा जननपदवी जाङ्घिकत्वं जहाति. जानुच्छायाद्विगुणसुभगां रङ्गभर्तुर्मदात्मा जङ्घां दृष्ट्वा जननपदवी जाङ्घिकत्वं जहाति. कामारामस्थिरकदलिकास्तम्भसम्भावनीयं क्षौमाश्लिष्टं किमपि कमला भूमिनीलोपधानम्. कामारामस्थिरकदलिकास्तम्भसम्भावनीयं क्षौमाश्लिष्टं किमपि कमला भूमिनीलोपधानम्. कामारामस्थिरकदलिकास्तम्भसम्भावनीयं क्षौमाश्लिष्टं किमपि कमला भूमिनीलोपधानम्. न्यञ्चत्काञ्चीकिरणरुचिरं निर्विशद्यूरुयुग्मं लावण्यौघद्वयमिव मतिर्मामिकारङ्गयूनः. न्यञ्चत्काञ्चीकिरणरुचिरं निर्विशद्यूरुयुग्मं लावण्यौघद्वयमिव मतिर्मामिकारङ्गयूनः. न्यञ्चत्काञ्चीकिरणरुचिरं निर्विशद्यूरुयुग्मं लावण्यौघद्वयमिव मतिर्मामिकारङ्गयूनः. सम्प्रीणाति प्रतिकलमसौ मानसं मे सुजाता गम्भीरत्वात् क्वचन समये गूढनिक्षिप्तविश्वा. सम्प्रीणाति प्रतिकलमसौ मानसं मे सुजाता गम्भीरत्वात् क्वचन समये गूढनिक्षिप्तविश्वा. सम्प्रीणाति प्रतिकलमसौ मानसं मे सुजाता गम्भीरत्वात् क्वचन समये गूढनिक्षिप्तविश्वा. नालीकेन स्फुरितरजसा वेधसो निर्मिमाना। रम्यावर्तद्युतिसहचरी रङ्गनाथस्य नाभिः। नालीकेन स्फुरितरजसा वेधसो निर्मिमाणा रम्यावर्तद्युतिसहचरी रङ्गनाथस्य नाभिः। नालीकेन स्फुरितरजसा वेधसो निर्मिमाणा रम्यावर्तद्युतिसहचरी रङ्गनाथस्य नाभिः। श्रीवत्सेन प्रतितविभवं श्रीपदन्यासधन्यं मध्यं बाह्वोर्मणिवररुचा रञ्जितं रङ्गधाम्नः। श्रीवत्सेन प्रथितविभवं श्रीपदन्यासधन्यं मध्यं बाह्वोर्मणिवररुचा रञ्जितं रङ्गधाम्नः। श्रीवत्सेन प्रथितविभवं श्रीपदन्यासधन्यं मध्यं बाह्वोर्मणिवररुचा रञ्जितं रङ्गधाम्नः। सान्द्रच्छायं तरुणतुलसी चित्रया वैजयन्त्या सन्तापं मे शमयति धियश्चन्द्रिकोदारहारम्। सान्द्रच्छायं तरुणतुलसी चित्रया वैजयन्त्या सन्तापं मे शमयति धियश्चन्द्रिकोदारहारम्। सान्द्रच्छायं तरुणतुलसी चित्रया वैजयन्त्या सन्तापं मे शमयति धियश्चन्द्रिकोदारहारम्। एकं दीलोपहितमितरं बाहुमाजानुलम्बं प्राप्तारङ्गे शयितुरखिलप्रार्थना पारिजातम्। एकं लीलोपहितमितरं बाहुमाजानुलम्बं प्राप्तारङ्गे शयितुरखिलप्रार्थना पारिजातम्। एकं लीलोपहितमितरं बाहुमाजानुलम्बं प्राप्तारङ्गे शयितुरखिलप्रार्थना पारिजातम्। दृप्तासेयं दृढनियमिता रश्मिभिर्भूषणानां चिन्ताहस्तिन्यनुभवति मे चित्रमालानयन्त्रम्। दृप्तासेयं दृढनियमिता रश्मिभिर्भूषणानां चिन्ताहस्तिन्यनुभवति मे चित्रमालानयन्त्रम्। दृप्तासेयं दृढनियमिता रश्मिभिर्भूषणानां चिन्ताहस्तिन्यनुभवति मे चित्रमालानयन्त्रम्। साभिप्रायस्मितविकसितं चारुबिम्बाधरोष्ठम् दुःखापाय प्रणयिनि जने दूरदत्ताभिमुख्यम्। साभिप्रायस्मितविकसितं चारुबिम्बाधरोष्ठं दुःखापाय प्रणयिनि जने दूरदत्ताभिमुख्यम्। साभिप्रायस्मितविकसितं चारुबिम्बाधरोष्ठं दुःखापाय प्रणयिनि जने दूरदत्ताभिमुख्यम्। कान्तं वक्त्रं कनकतिलकालङ्कृतं रङ्गभर्तुः स्वान्ते गाढं मम विलखति स्वागतोदारनेत्रम्। कान्तं वक्त्रं कनकतिलकालङ्कृतं रङ्गभर्तुः स्वान्ते गाढं मम विलगति स्वागतोदारनेत्रम्। कान्तं वक्त्रं कनकतिलकालङ्कृतं रङ्गभर्तुः स्वान्ते गाढं मम विलगति स्वागतोदारनेत्रम्। माल्यैरन्तस्थिरपरिमलैर्वल्लभास्पर्शमान्यैः कुप्यच्चोलीवचनकुटिलैः कुन्तलैश्लिष्टमूले। माल्यैरन्तस्थिरपरिमलैर्वल्लभास्पर्शमान्यैः कुप्यच्चोलीवचनकुटिलैः कुन्तलैश्लिष्टमूले। माल्यैरन्तस्थिरपरिमलैर्वल्लभास्पर्शमान्यैः कुप्यश्चोलीवचनकुटिलैः कुन्तलैश्लिष्टमूले। रत्नापीडद्युतिशबलिते रङ्गभर्तुः किरीटे राजन्वत्यस्थितिमधिगता वृत्तयश्चेतसो मे। रत्नापीडद्युतिशबलिते रङ्गभर्तुः किरीटे राजन्वत्यस्थितमधिगता वृत्तयश्चेतसो मे। रत्नापीडद्युतिशबलिते रङ्गभर्तुः किरीटे राजन्वत्यस्थितिमधिगता वृत्तयश्चेतसो मे। पादाम्भोजं स्पृशति भजते रङ्गनाथस्य जङ्घाम् ऊरुद्वन्द्वे विलगति शनैर्ऊर्ध्वमभ्येति नाभिम्। पादाम्भोजं स्पृशति भजते रङ्गनाथस्य जङ्घाम् ऊरुद्वन्द्वे विलगति शनैर्ऊर्ध्वमभ्येति नाभिं पादाम्भोजं स्पृशति भजते रङ्गनाथस्य जङ्घाम् ऊरुद्वन्द्वे विलगति शनैर्ऊर्ध्वमभ्येति नाभिम्। वक्षस्यास्ते वलति भुजयोर्मामिकेयं मनीषा वक्त्राभिख्यां पिबति वहते वासनां मौलिबन्धे। वक्षस्यास्ते वलति भुजयोर्मामिकेयं मनीषा वक्त्राभिख्यां पिबति वहते वासनां मौलिबन्धे। वक्षस्यास्ते वलति भुजयोर्मामिकेयं मनीषा वक्त्राभिख्यां पिबति वहते वासनां मौलिबन्धे। कान्तोदारैरयमिह भुजैः कङ्कणज्जाकिनाङ्कैः लक्ष्मीधाम्नः पृथुलपरिघैर्लक्षिता भीतिहेतिः। कान्तोदारैरयमिह भुजैः कङ्कणज्जाकिनाङ्कैः लक्ष्मीधाम्नः पृथुलपरिघैर्लक्षिता भीतिहेतिः। कान्तोदारैरयमिह भुजैः कङ्कणज्जाकिनाङ्कैः लक्ष्मीधाम्नः पृथुलपरिघैर्लक्षिता भीतिहेतिः। अग्रे किञ्चिद्भुजगशयनस्वात्मनैवात्मनः सन् मध्ये रङ्गं मम च हृदये वर्तते सावरोधः। अग्रे किञ्चिद्भुजगशयनस्वात्मनैवात्मनः सन् मध्ये रङ्गं मम च हृदये वर्तते सावरोधः। अग्रे किञ्चिद्भुजगशयनस्वात्मनैवात्मनः सन् मध्ये रङ्गं मम च हृदये वर्तते सावरोधः। रङ्गास्थाने रसिकमहिते रञ्जिता शेषचित्ते विद्वत्सेवा विमलमनसा वेङ्कटेशेन क्लिप्तम्। रङ्गास्थाने रसिकमहिते रञ्जिता शेषचित्ते विद्वत्सेवा विमलमनसा वेङ्कटेशेन क्लिप्तम्। रङ्गास्थाने रसिकमहिते रञ्जिता शेषचित्ते विद्वत्सेवा विमलमनसा वेङ्कटेशेन क्लिप्तम्। अक्लेशेन प्रणिहितधियामारुरुक्षोरवस्था भक्तिं गाढां दिशतु भगवद्ध्यानसोपानमेतत्। अक्लेशेन प्रणिहितधियामारुरुक्षोरवस्थां भक्तिं गाढां दिशतु भगवद्ध्यानसोपानमेतत्। अक्लेशेन प्रणिहितधियामारुरुक्षोरवस्थां भक्तिं गाढां दिशतु भगवद्ध्यानसोपानमेतत्। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। वादिद्विपशिरोभङ्गपञ्चाननपराक्रमः श्रीमान् वेङ्कटनाथार्यशिरं विजयतां भुवि। श्रीमते निगमान्तमहादेशिकाय नमः।